अस्य श्रीनृसिंहद्वादशनामस्तोत्रमहामन्त्रस्य वेदव्यासो भगवान् ऋषिः, अनुष्टुप् छन्दः, लक्ष्मीनृसिंहो देवता, श्रीनृसिंहप्रीत्यर्थे विनियोगः। ध्यानं स्वभक्तपक्षपातेन तद्विपक्षविदारणं नृसिंहमद्भुतं वन्दे परमानन्दविग्रहं। स्तोत्रं प्रथमं तु महाज्वालो, द्वितीयं तु उग्रकेसरी, तृतीयं वज्रदंष्ट्रश्च, चतुर्थं तु विशारदः, पञ्चमं नारसिंहश्च, षष्ठः कश्यपमर्दनः, सप्तमो यातु हन्ता च, अष्टमो देववल्लभः, नवप्रह्लादवरदो दशमोऽनन्तहस्तकः, एकादशो महारुद्रो द्वादशो दारुणस्तथा। द्वादशैतानि नामानि नृसिंहस्य महात्मनः। मन्त्रराजेति विख्यातं सर्वपापविनाशनं, क्षयापस्मारकुष्ठादि तापज्वरनिवारणं, राजद्वारे महाघोरे सङ्ग्रामे च जलान्तरे, गिरिगह्वार आरण्ये व्याघ्रचोरामयादिषु, रणे च मरणे चैव शमदं परमं शुभं, शतमावर्तयेद्यस्तु मुच्यते व्याधिबन्धनात्, आवर्तयेत् सहस्रं तु लभते वाञ्छितं फलम्। इति श्रीनृसिंहद्वादशनामस्तोत्रं सम्पूर्णम्।